शारङ्ग कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम् देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थन् देवानाम् हिताय वै नमस्तेस्तु महा रौद्रे महाघोर पराक्रमे स्ते अल्प अर्ध मात्रे ಜಾಸ್ತಿ ಮಾಡ್ಕೋಬೇಕು ಅವಗ್ರಹ ಇದೆ ಮಹಾ ಬಲೇ ಮಹೋत्साहे ಮಹಾ ಭಯವಿನಾಶಿನಿ ತ್ರಾಹಿมาಂ ದೇವಿ ದುಷ್ಪರೀಕ್ಷ್ಯೇ ಶತ್ರೂಣಾಂ ಭಯವರ್ಧಿನಿ प्राच्याम् रक्षतु मामैन्द्री आग्नेय्यामग्निदेवता दक्षिणे वतु वाराहि इोण्णे अर्धमात्रे स्वल्प दीर्घमाकळि दक्षिणे वतु वाराहि नैऋत्याम् खड्गधारिणी प्रतीच्याम् वारुणी रक्षे द्वायव्याम् मृगवाहिनी उदीच्यां पातु कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणी मे रक्षेदधस्ताद्वैष्णवी तथा नी दीर्घमाडिल्ली ब्रह्माणी एवम् दश दिशो रक्षेच्चामुण्डा शववाहना जयामे चाग्रत पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेदु मोध्नि व्यवस्थिता मालाधरीललाटे च भ्रुवौरक्षेद्यशस्विनी